सराहितहिता चारात्मभूतेश्वरो निस्योऽपि स्वयमेव सर्वस्वभो देवेश्वरः शङ्करः तेने तस्य निजावतारनिहितं रूपं निधायात्मना आद्यः शङ्करपादेव शरणिं वेदान्ततत्त्वैतं सतिदं हि तत्त्वमसि यत् सिद्धान्तजाताश्रितं संस्थाप्यैव भुवि प्रसिद्धमखिला मल्पायुषि प्राप्तवान् मूलाम्नायैतिह सर्वविदितं पीठं च काञ्चास्थितम् आदौ शङ्करपादभूषितश्रुते प्राथम्यमेवाश्रितं तत्पीठं भुवि चन्द्रशेखरसरस्वत्याहितख्यातिभिः संसिद्धं च जयेन्द्रपादनिहितः ख्यात्या कृतं व्यापकं प्राज्ञश्रीविजयेन्द्रपादविजयात् द्वैतं महासम्प्रति विश्वास्यस्य हितं स्वधर्मचरणं संरक्षतीह स्वयं सर्वेषां हि सनातनाश्रितधियां कल्याणसंसिद्धये सेवाधारितजीवलक्ष्यविततौ धृत्वा हि धर्मध्वजां दूरोपेक्षितमन्दिरादिषु पुनर्दीपं निधाय ज्वलत् विद्वत्श्रीविजयेन्द्रभूतिचरणाः कुर्वन्ति देशाटनम्।